वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। व्याकरणशास्त्रे प्रसिद्धाः परमपूजनीयाः सन्ति एते त्रयः मुनयः। तत्र पाणिनिः सूत्रकारः, वररुचिः वाक्यकारः, पुनश्च भगवान् पतञ्जलिः भाष्यकारः च। महर्षिः पाणिनिः अष्टाध्यायी इति व्याकरणग्रन्थं रचितवान्। तस्य पिता शलङ्कुः, माता दाक्षिः। अहीकः इति पाणिनेः पूर्वतनं नाम आसीत्। सः पणिनः गोत्रे उत्पन्नः इति कारणात् पाणिनिः इति नाम आगतम्। तस्य ग्रामः शालातुरः इति। स च प्रदेशः इदानीं पाकिस्तानदेशे लाहोर इति प्रदेशः इति श्रूयते। नृत्तावसाने नटराजराजो ननाद ढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। एकदा नटराजराजः दक्षिणामूर्तिः परशिवः सनकादिसिद्धान् उद्धर्तु कामः स्वीय नृत्तावसाने संगीतवाद्यं ढक्कां नवपञ्चवारम् अर्थात् 14 वारं ननाद। तान् शब्दान् स्वीकृत्य महर्षिः पाणिनिः वर्णरूपेण परिवर्तितवान्। तानि अक्षराणि एव माहेश्वरसूत्राणि इति कथितानि। तानि माहेश्वरसूत्राणि यथा अ ए उन् ऋ दृक् ए ओं ऐ औच् हयवरट् लन् ञमङणनं झभन् घढधष् जबगडगश् खफ छठ थ जटतौ कपै शशसर् हल् इति माहेश्वरसूत्राणि।